गणेशपुराणम् क्रीडाखण्ड सप्तचत्वारिंशोऽध्यायः। देवोदासस्य राजपरित्यागः। राजोवाच अवश्यं मुनिशार्दूल करिष्ये वचनं तव करवाण् यन्यथा चेन्मे शपथोऽस्ति हरस्यः। गृत्समदवाच एवं तेन सर्वजनाः काशीस्था स्ववशीकृताः त्यक्त्वा सर्वाणि कर्माणि तमेव परिसेविरे। भूतं भव्यं प्रकृष्टं भविष्यं च विवृण्वत ततो विष्णोर्बौद्धरूपी पञ्चक्रोशात् बहिः स्थितः आगत्य मायया मोहं जनयन् सर्वदेहिनां श्रुतिस्मृतिविरुद्धं स्वपाठ्यधर्मवृषं द्विषन् सोऽपि स्ववचनात् सर्वान् वशं चक्रे महाजनान् साकारभजनं सर्वं दूषयामास सादरम्। किमर्थं पार्थिवी मूर्तिर्अर्च्यते तैजसीरपि सर्वो जनो मूढमणाः परात्मनि हृदि स्थिते। वृक्षाणां जीवतां छेदः पशूनामपि हिंसनं कुरुते स्वस्य वित्तानि परस्मै प्रयच्छति। नष्टे देहे तु भूतानि लीयन्ते पञ्च पञ्चसु स्वयमेव हि भोक्तव्यं पक्वान्नं सघृतं मुदा। देहात्मा परिपूज्योऽसौ नानाभोगैर्यथा सुखं ततः सर्वे जनाः स्वं स्वं मार्गं मुक्त्वा तथा भवन्। ब्राह्मणानपि संत्यज्य भ्रुभुजोर्भोगमुत्तमम् तत्पत्नीकमाला नाम पूरयन्ति मनोरथान्। स्थिता वाराणसीवासी स्त्रियः सर्वा व्यमोहयत् बोधयामास यत्नेन दुष्टमार्गं दिने दिने। विद्यन्ते बुद्धयस्तेषां पुरग्रामनिवासिनां स्वदेहे भर्तृदेहेयोऽन्यस्य देहे स एव तु स्वदेहे भर्तृदेहेयोऽन्यस्य देहे स एव तु न विद्यते पुमान्यद्वन्मुखनासाकरादिभिः तथात्मानैव भिद्येत देहैरेतैश्चतुर्विधैः। एवं प्रलोभितकान्ताः पुंसोऽन्यानपि भेजिरे। ब्राह्मणा अग्निहोत्रेषु यज्ञेषु शिथिलादराः व्रते दाने च होमे च देव ब्राह्मण पूजने। पशूनां यज्ञीयाणां च छेदने संशयं ददुः। परस्परं गृहे जन्तोर्भुभजुर्भोगमुत्तमम् स्वयमेव भुभुजिरे। श्राद्धानि च व्रतानि च एवं च धर्मलोपोऽभूत् येन स्ववृद्धिरेव च।
तत बौद्धो जगामाशो दिवोदासस्य मन्दिरम् पूजितपरया भक्त्या सत्येन स्वासने शुभे तत ऊचे दिवोदासं वाक्यं वाक्यविशारदः बौद्ध उवाच शृणु राजन् हितं वच्मि श्रुत्वा तत्कुरु सादरम् इयं वाराणसी शूलभृतनिर्मायी तेजस प्रलयेऽपि त्रिशूलाग्ने ध्रियते सर्वजन्तुभिः पुण्यवद्भिरेहस्तेयं वृतौ मोक्षमभीप्सुभिः पापात्मानो भैरवेण क्रियन्ते बहिरेव च रक्षणं पुण्यकर्तॄणां क्रियते तेन च तव पुण्यं स्थितं यावत् तावदत्र स्थितो भवान् काश्यां राज्यं प्रकुर्वाण इदानीं न तथा भवान् पापं च सम्प्रवृत्तं ते राज्ये नरककृन्नृप नृप उवाच सम्यगोक्ते त्वया मह्यं करिष्ये वचनं तव ज्योतिर्वेदाढुण्डिना च प्रोक्तं तत्सत्यमेव तत् वद मे त्वं च कश्चामि मद्धितार्थमिहागतः यदि वेत्तुं मया शक्यं तत्त्वं ते पुरुषोत्तम क उवाच ततः स करुणावेष्टो दर्शयामास तं नृपम् निजं चतुर्भुजं रूपं शङ्खचक्रगदाधरम् समष्टिव्यष्टिरूपेण चिद्रूपं च प्रदर्शितम् ततो नृपो नमस्कृत्य पुपूज परया मुदा ननर्त परया भक्त्या तद्दर्शनमहोत्सवः धन्योऽहम् इति तप्राह पितृभ्यां सहितो नघ पूर्वं राज्यं परित्यज्य तपस्तप्तं मया बहु ब्रह्मणेदं बलान् मह्यं दत्तं राज्यमनुत्तमम् त्वद्दर्शनात् जन्ममृत्ति गते मे नात्र संशयः इदमेव परं याचे त्वमहं शरणं गतः मुनिरुवाच इत्युक्त परमात्मासौ प्रोक्तवान् नृपसत्तमम् विश्वेश्वर प्रसादाच्च तवापि राजसत्तमा भविता परमामुक्तेस्त्यक्त्वा राज्यं सुखी भव भैरवो दण्डपाणिश्च बहिकुर्यादतोऽन्यथा एवमाकर्ण्य तद्वाक्यं चिन्तां परमिकाम्ययो ध्यात्वा विचार्य तद्धेतुं बोध सर्वमेव सः ज्योतिर्वेदं गणेशं च बौद्धं मायाविनं हरिम् प्रणम्य शिरसा भक्त्या कोऽसीति निजगादतम् सोऽपि बुद्ध्वा महाविष्णुर्निजं रूपं समास्थितः चतुर्भुजं शङ्खचक्रगदापद्मधरं विभुं पीताम्बरसमायुक्तं सर्वलोकाश्रयं परम् उवाच तं नृपपूज्य धन्योऽहं मम पूर्वजाः यन्मोक्षदं
पदयुगं दृष्टं पुण्यप्रभावतः देहि मे परमां मुक्तिं मुद्रामेतां गृहाण च बलाद्दत्तं ब्रह्मणा मे शास्तु राज्यं शिवो निजम् ततो जगादतं विष्णुः शिवो मुक्तिं प्रदास्यति कवच एवमुक्त्वा दिवोदासं महायोगेश्वरो हरिः अन्तर्हित पुनर्यायात् बौद्धरूपी निजाश्रमम् प्रेषयामास दूतं स शिवागमनहेतवे दिवोदासस्य राज्ये मे धर्मवृद्धि कृता बहु ज्योतिर्वेदा गणेशेन त्यक्तं राज्यं नृपेण ते शीघ्रमाया हि विश्वेश निजां वाराणसीं पुरीम् ततो राजचिह्नं त्यक्त्वा तेऽप्ये परन्तपः प्रासादे परमे स्थाप्य शिवलिङ्गं सुविश्रुतम् स्वनाम्ना मोक्षदं पुंसां सकामानां तु कामदं प्रतीक्षन् दर्शनं तस्य शङ्करस्यार्थदायिनः प्रतीक्षन् दर्शनं तस्य शङ्करस्यार्थदायिनः इति श्रीगणेशपुराणे क्रीडाखण्डे 47.